हरिः ॐ हिरण्यवर्णां हरिणी सुवर्णरजतस्रजा चन्द्रां हिरणमयीं लक्ष्मी जातवेदो ेदो लक्ष्मीमनपगामिनी यस्याम हिरण्यं विन्देयं गामश्वं पुरुषानश्वपूर्वां प्रथमध्वा हस्तिनादप्रबोधिनी श्रियं दे ये श्रीर्मादेवी जुषता कासोऽस्मितां हिरण्यप्राकारा आद्रादेवी ज्वलन्ती तृप्तान्तपर्यन्ती पद्मे स्थितां पद्मवर्णाम् मिहोपध्यये श्रियं चन्द्रां प्रभासां यशसा ज्वलन्ती श्रियं लोके देवजुष्टामुदारा तां पद्मिनीं शरणमहं प्रपद्ये वर्णे तपसोऽधि जातो वनस्पतिस्तव वृक्षोऽथ बिल्वः तस्य फलानि तपसानुदन्तु मायान्त रायाश्च बाह्या अलक्ष्मीः ओम् णिना सह प्रादुर्भूतो सुराष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे क्षुत्पिपासां अलक्ष्मी अलक्ष्मीन्नाशयाम्यः अभूतिम असमृद्धिं च सर्वान् निर्णुदमे गृहा गन्धद्वारान् दुराधर्शान् नित्यपुष्टान् करि प्रजाभूता मयि सम्भवकर्दमा श्रियं वासय मे कुले मातरं पद्ममालिनीपस्त्रिजन्तु स्निग्धानि चिक्लीतवस मे गृहे निचदेवी मातरम् श्रियं वासयमी